हरि ओम महोदय पश्यन्तु अत्र उद्यानस्य एकं चित्रम् अत्र जलस्थल अत्र जलः भवति अत्र चषकः अस्ति चषकः कथं शिकुळि मध्ये तत्र बन्धनं भवति अत्र पश्यन्तु एतदेकः चषकः एतत् शिकुळि एतत् अस्माकं भारतस्य व्यवस्था अत्र पश्यन्तु एष मनुष्यः बहु कष्टं प्राप्स्यति किमर्थं चषकः किमर्थं शिकुळि मध्ये बन्धनं भवति Because of citizen of India, we are so much responsible person that we can take Yes. glass to our house. That's why for the safety of this glass, they have changed it. किमर्थं सचेतनः जनाः किं सचेतनं न भवन्ति जनाः चौर्यकार्यं किमर्थं करोति Yes, जन DNA रच. तर्हि पितामातः तत्र दोषः अस्ति पितामाता यदा अत्र देखन्तु सेव वाटर सेव लाइक दया करी मुह हाथ धुवन्तु नाही अत्र सिटिजन एषः अत्र मुखप्रक्षालनं करोति अत्र यदा लिखति लेखनमस्ति अत्र मुखप्रक्षालनं न करणीयं परन्तु एषः बालकः किं करोति मुखप्रक्षालनं करोति तत्र देखन्तु बालिका कथं रील्स् कुर्वन्ति बालिका सदा सर्वदा रील्स् कृत्वा तत्र इन्स्टाग्राम् मध्ये स्थापयन्ति अत्र शुनकः अटति